वन्दे वेदान्तदेशिकं श्री दशावतारस्तोत्रे षष्ठश्लोकः। अत्र वामनावतारः विषयः। वामनः अर्थात् खर्वः कुब्जः इति। अवतारेऽस्मिन् अयं विशेषः यत् औदार्यजलधिः स्वयं भगवान् याचको भवति। अस्य अवतारकारणम् ईषदुच्यते आदौ। प्रह्लादरक्षणाय भगवान् नृसिंहरूपेण अवतरति। प्रह्लादस्य पुत्रः विरोचनः, तस्य विरोचनस्य पुत्रः महाबलिः अर्थात् प्रह्लादस्य पौत्रोऽयं महाबलिः इति राक्षसः। हिरण्यकश्यपोः राक्षसपरम्परेयं महाबलिः महान् बलवानेव, न केवलं वीरपराक्रमादिषु अपि तु करुणा औदार्यादिगुणेषु च। सः स्वपराक्रमेण त्रिभुवनं जितवान्, येन देवराजस्य इन्द्रस्य प्राबल्यं नष्टं। देवेन्द्रेण प्रार्थितः श्रीवैकुण्ठनाथः स्वयं भुवि अवतरति तदा। यदि इन्द्रः स्वयं याचते तदापि महाबलिः तम् अपेक्षितं दद्यात्। कथञ्चित् देवेन्द्रः भुवि स्वपादस्थापनं नेच्छति, देवाधिदेवं प्रार्थयति। यत्र देवादिदेवः देवेन्द्रेणापि निराकृतं कार्यं स्वयं स्वीकरोति, याचना इति। साक्षात् श्रीमहाविष्णुः मनुष्यरूपेण चचार वसुधातले इत्युक्तरीत्या सः परमपुरुषः समायातः, सोऽपि ब्राह्मणवटुरूपेण। एतत् ज्ञात्वा महाबलेः कुलगुरुः शुक्राचार्यः तं सावधानेन व्यवहर्तुं सूचयति। तस्य परामर्शमपि अवधीर्य महाबलिः याचनाय आगन्तुं वटुं पृच्छति। वटुः केवलं पादत्रयपरिमितं भूभागं दातुम् आग्रहं करोति, अभ्यर्थयति। महाबलिः स्वगुरोः निर्देशमपि अविगणयन् तथास्तु इत्यङ्गीकरोति। तदा वामनः स वटुः एकं पादं प्रसार्य सर्वां भूमिम् आक्रान्तवान्, द्वितीयं पादम् आकाशे निक्षिप्य अन्तरिक्षगतं सर्वं व्याप्तवान्। तृतीयपादं कुत्र स्थापनीयमिति पृष्टे सति महाबलिः स्वशिरः प्रदर्शयति। तदुपरि पादं संस्थाप्य तं पाताललोकं प्रापयति भगवान्। अत्र विषयत्रयं मुख्यं। वामनः विक्रमो भूत्वा लोकत्रयम् आक्रमते इति अयं विषयः एकः प्रथमः। यदा भगवतः पादं ब्रह्मलोकं प्राविशत् तदा चतुर्मुखः तस्य प्रक्षालनं जलेन कृतवान्। तच्च जलं परमपवित्रा नदी गङ्गानदीरूपेण प्रावहत् इति विषयः द्वितीयः अयं विषयः। तृतीयस्तावत् तां गङ्गां स्वजटायां समावेश्य गङ्गाधरो अभूत् शङ्करः। एतद्विषयत्रयमेव वामनावतारविशेषत्वेन उपस्थापयति कविः। आदौ व्रीडाविद्ववदान्यदानवयशो नासीरघाटीभटः त्रय्यक्षं मकुटं पुनन्नवतु नस्त्रैविक्रमो विक्रमः। यत्प्रस्तावसमुज्झितध्वजपटी वृत्तान्तसिद्धान्तिभिः श्रोतोभिः सुरसिन्धुरष्टसु दिशासौधेषु दोधूयते। पदविभागम् अन्वयक्रमे पश्यामः वयम्। अन्वयः इत्थं। व्रीडाविद्धवदान्यदानवयशः नासीरधाटीभटः त्रय्यक्षं मकुटं पुनन् त्रैविक्रमः विक्रमः नः अवतु। यत्प्रस्तावसमुच्छ्रितध्वजपटी वृत्तान्तसिद्धान्तिभिः स्रोतोभिः सुरसिन्धुः अष्टसु दिशासौधेषु दोधूयते। अत्र क्रियापदद्वयं पुनः। अवतु दोधूयते इति। अवरक्षणे इति धातोः लोट् रूपमिदम् अवतु इति। धूयि कम्पने इत्यस्य धातोः यङन्तरूपमिदं।
यङन्तेपि लट् लकाररूपं यथा अन्योदाहरणानि दोधूयते इतिवत् अन्योदाहरणानि नरीनृत्यते दरीदृश्यते रोरुद्यते सोषुप्यते दन्दह्यते इत्यादि पदानि यानि सन्ति तादृशपदेषु पुनः यङन्तरूपं यङ् प्रत्ययः अत्र विशेषतः उपयुज्यते निरन्तरतया करोति इत्यर्थे नैरन्तर्येण क्रियते इति अस्य भावः क्रियापदद्वयेन वाक्यद्वयं वक्तव्यं भवति तत् पश्यामः वयम् आदौ प्रतिपदार्थम् इत्थं व्रीडा नाम लज्जा विद्धः आघातेन व्याकुलः विद्धशब्दस्य प्रयोगः यथा क्रियते गोलिकया विद्धः बाणेन विद्धः तद्वत् अन्यं दीनवत् याचनावसरे अस्माभिः सामान्यैरपि लज्जामनुभूयते खलु तर्हि अत्र देवाधिदेव एव याचनार्थम् उपक्रमते तया लज्जया क्षोभितः इत्यर्थः व्रीडाविद्धशब्दस्य वदान्यः दानवीरः अत्र महाबलिः वदान्यः इति वदान्य इति शब्दस्यापि प्रयोगः स्वरसः अत्र यतोहि वरः दत्तश्चेदपि यावदपेक्षितं तत् सर्वं दत्तं तथापि वदान्यत् अन्यं वरं वृणीष्वे इति पुनः पुनः याचनं प्रचोदनं तादृशः औदार्यसागरः इत्यर्थे वदान्यशब्दस्य प्रयोगः दानवः राक्षसः यशः तस्य राक्षसस्य महाबलेः कीर्तिः नासीरः तस्य अग्रभागः अर्थात् तत्पूर्वमेव धाटीभटः अतिवेगेन धावमानः सेवकः धाटीभटः अयमपि शब्दः विशेषतया त्वरासूचनार्थं धाटीभटः इत्ययं प्रयोगः स्वरसः अत्रापि त्रय्यक्षं त्रीणि अक्षीणि यस्य सः त्रय्यक्षः तं शिवं मकुटं किरीटः किरीटशब्दः पुनः पुल्लिङ्गनपुंसकलिङ्गयोः वर्तते किञ्च मकुटशब्दस्य नपुंसकलिङ्गे एव प्रयोगः पुनन् पावनीकुर्वन् त्रैविक्रमः त्रिषु लोकेषु प्रसारयितुं योग्यः विक्रमः विशेषतया क्रमते इति विक्रमः अत्र विक्रमशब्देन साक्षात् भगवान् नोक्तः किञ्च विक्रमशब्देन तत्पदं पादः उक्तः नः तादृशपादः अस्मान् नः अवतु रक्षतु यत्प्रस्तावः यस्मात् आरम्भात् प्राक् अर्थात् शिवस्य गङ्गायाः जटाजूटप्रवेशात् प्राक् इत्यर्थः समुच्छ्रित समुन्नतस्थानात् ध्वजः पताका पटी वस्त्रं ध्वजवस्त्रं वृत्तान्तः तद्गतचरित्रस्य अत्र आहत्य महाबलेः कीर्तिविशेषः उक्तः सिद्धान्तिभिः सदृशैः सिद्धान्तशब्दस्यापि अत्र विशेषः वक्तव्यः सिद्धान्तशब्दस्य सिद्धः अन्तः यस्य सः सिद्धान्तः वस्तुतः एकस्य विषयस्य इदमित्थम् इति निष्कर्षः अपि च तस्य प्रमाणादिभिः सुष्ठु निरूपणं तदुत्तरं निरूपणोत्तरं सः सिद्धान्तो भवति अत्र प्रयोगे सिद्धान्तः महाबलेः दानगुणस्य विशेषः अर्थात् महाबलेः कीर्तिविषये असंशयात्मिका बुद्धिः एव सिद्धान्तः सिद्धान्तं येनं यः जानाति सः सिद्धान्तिः भवति सिद्धान्ति इति शब्दस्य बहुवचनरूपं तृतीयान्ते सिद्धान्तिभिः इति भवति आहत्य त्रिषु लोकेषु प्रवहन्त्याः गङ्गायाः फेनः महाबलेः यशो प्रख्यापनैर्वा सिद्धान्तिभिरिव सन्दृश्यन्ते इति कविहृदयं स्वरसम् अष्टसु सर्वदिक्षु दिशासौधेषु दिक् इति सौधं तेषु प्रत्येकं दिक् यदि प्रासादसौधवत् समुन्नतं भवेत् तदा तादृशप्रयोगः दिशासौधेषु
दोधूयते निरन्तरतया धवति धूनयति इति। तात्पर्यमत्र याचनावसरे यथा पूर्वमुक्तं लज्जया विद्धः सन् दानशौण्डस्य दानवीरस्य राक्षसस्य अत्र महाबलेः कीर्तिं प्रसारयन्निव पादं न्यस्यति वामनः। तदा तत्पादं ब्रह्मलोके चतुर्मुख ब्रह्मणा प्रक्षालितं जनं पावननदीरूपेण परिवर्तिता सती ब्रह्मलोकात् साक्षात् कैलासस्थितशङ्करस्य जटां प्रविशति। एवं शिवस्य जटां पवित्रीकुर्वन् त्रिषु लोकेषु प्रसारितः विक्रमः पदन्यासः पादपङ्कजम् अस्मान् रक्षतु इति प्रथमपादद्वयस्य सारः। द्वितीय-तृतीयपादयोः प्रस्तावयति यत्प्रस्तावात् अर्थात् शिवस्य जटाजूटप्रवेशात् पूर्वं सुरसिन्धुः अर्थात् गङ्गा स्रोतोभिः जलसमूहैः स एव अर्थात् जलप्रवाहः जलसमूह एव अत्र ध्वजपटी इव। पुनरत्र वृत्तान्तसिद्धान्तिभिः नाम जलसमूह एव महाबलेः कीर्तिं प्रख्यापमानाः सिद्धान्तिनः इव अष्टसु दिशासौधेषु दिशा एव सौधमत्र तादृशेषु समुन्नतगोपुरेषु इति ध्वजस्य वस्त्रं दोधूयते ध्वुञ् धातोः यत् प्रत्ययः पूर्वमुक्तः प्रकर्षेण क्रियते इत्यर्थः। यथा नरी नृत्यते दरी दृश्यते इत्यादिषु प्रकर्षेण क्रियते निरन्तरतया क्रियते सम्भूय क्रियते इत्यर्थः वर्ण्यते। तद्वदत्र दोधूयते इत्यस्यापि सम्यक् धवति धूनयति इति अर्थः उच्यते। आहत्यत्र जलप्रस्रवणावसरे श्वेतवर्णः फेनः सञ्जायते स एव ध्वजपटी इव दशसु दिक्षु तस्य महाबलेः कीर्तिं प्रख्यापयति इति कविनयः स्वर्सः। अत्र कीर्तिः यशः श्वेतवर्णीयो भवति इति कविसमयः। अत एव तस्य उपमानं हिमवत् फेनवत् इति कविभिः क्रियते। अत्र कवेः पदप्रयोगः भावनायाः अभिव्यक्तिः सर्वोपरि पुनः तस्य कल्पनाशक्तिः अस्माभिः अनुभोक्तुं शक्यन्ते इत्यत्र नास्ति संशयः। अग्रिमश्लोकः अग्रिमे भागे चर्च्यते। निगमान्तमहादेशिकाय नमः। व्रीडाविद्ववदान्यदानवयशो नासीरघाटीभटः त्रय्यक्षं मकुटं पुनन्नवतु नस्त्रैविक्रमो विक्रमः यत्प्रस्तावसमुज्झितध्वजपटी वृत्तान्तसिद्धान्तिभिः श्रोतोभिः सुरसिन्धुरष्टसु दिशासौधेषु दोधूयते।